ॐ श्रीपरमात्मने नमः अथ तृतीयोऽध्यायः अर्जुन उवाच जायसि कर्मणास्ते मता बुद्धिर्जनार्दना तत् किं कर्मणि घोरेमा नियोजयसि केशवा व्यामिश्रेणेव वाक्येन बुद्धिं मोहायसि वे तदेकं वद निश्चित्य येन श्रेयोहमाप्नुया श्रीभगवानुवाच लोकेऽस्मिन् विविधानिष्ठा पुरा प्रोक्तामयानघ ज्ञानयोगेन साङ्ख्यानाम् कर्मयोगेन योगिना न कर्मणामनारम्भान् नैः पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिम् समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत् कार्यते हवश कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार उच्यते यस्त्वीन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मयोग कर्मयोगमसक्ता सा विशिष्यते नियतं कुरु कर्मजायो ह्य कर्मणः शरीरयात्रापि च ते न कर्मणः यज्ञार्थात् कर्मणो न्यात्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर स यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्व मेषवोऽस्तिष्टकामधु देवान् भावयतानेन ते देवा भावयन्त्व परस्परं भावयन्त श्रेयः परमवाप्स्यथ इष्टान् भोगान्नि देवा दास्यन्ते यज्ञभाविताः तैर्दत्ता न प्रदायेभ्यो यो भुङ्क्तेस्तेन एव स यज्ञशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्बिहैः पुञ्जते ते त्वघम् पापा ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि परजन्यादन्नसंभवः यज्ञाद्भवति परजन्यद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञैः प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्याकृतेनार्थो नाकृतेनेह कश्चन न ना चास्य सर्वभूतेः कश्चिदर्थव्यपाश्रयः तस्मादसप्तसतम् कार्यं कर्म समाचर असक्तो ह्याचरं कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धि मास्थिताजनुकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि यदि ह्यहं न वर्तेयम् जातु कर्मण्य तन्द्रितः मम वर्त्मानुवर्तन्ते सर्वश पार्थसर्वश युरिमे लोका न कुर्यां कर्म चेदहं सङ्करस्य च कर्ता स्यामुपहन्यामि मम प्रजाः सक्ता कर्मणि विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा चिकिरीषुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनये दज्ञानं कर्मसन्धिना जोषयेत्सर्वकर्माणि सर्वकर्माणि युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणीषु गुणा इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु ता न कृत्स्नविदो म कृत्स्न विन्न विचालयेत् मयि सर्वाणि कर्माणि निराशीर निराशीर्निर्ममो भूत्वा विगतज्वर ये मे मतमिदं मनुतिष्ठन्ति मानवाः श्रद्धावन्तो न शूयन्तो मुच्यन्ते ते भक्ति कर्मभिः एत्ते तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धिनष्टा चेतसः सदृशं चेष्टते स्वस्या प्रकृतेर्दानवानपि प्रकृतिं यान्ति भूतान् निग्रहा किं करिष्यति इन्द्रियसीन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्णवशमागच्छेत् सौ यस्यापरिपन्थिना श्रेयान् स्वधर्मो विगुण परधर्मात्स्वनुष्ठिता स्वधर्मे निधनं श्रेय परधर्मो अर्जुनोवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिवनियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनामिह वैरिणम् भूमेनावृयते वह्निर् दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन दानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्कुरेणा च इन्द्रियाणि मनो बुद्धि हरस्याधिष्ठानमुच्यते एतर्विमोहयत्तेष दानमावृत्य देहि तस्मात्त्वमिन्द्रियाणि आदौ नियम्याभरतर्षभा पाप्मानं प्रजहेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याःन्द्रियेभ्य परं मनः मनसस्तु परा बुद्धिर् यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्या संस्तभ्यात्मानमात्मना शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः हरिः ॐ तत्स